अथ षष्टितमः सर्गः। तस्य तद्वचनम् श्रुत्वा बालिसूनुरभाषत। अश्विपुत्रौ महावेगौ बलवन्तौ प्लवङ्गमौ पितामहवरोत्सेकात् परमम् दर्पमास्थितौ। अश्विनोर्माननार्थम् हि सर्वलोकपितामहः सर्वावध्यत्वमतुलमनयोर्दत्तवान् पुरा। वरोत्सेकेन मत्तौ च प्रमथ्य महतीम् चमूम् सुराणाममृतम् वीरौ पीतवन्तौ महाबलौ। एतावेव हि सङ्क्रुद्धौ सवाजिरथकुञ्जराम् लङ्काम् नाशयितुम् शक्तौ सर्वे तिष्ठन्तु वानराः। अहमेकोऽपि पर्याप्तः स राक्षसगणाम् पुरीम् ताम् लङ्काम् तरसा हन्तुम् रावणम् च महाबलम्। किम् पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः कृतास्त्रैः प्लवगैः शक्तैर्भवद्भिर्विजयैषिभिः। वायुसूनोर्बलेनैव दग्धा लङ्केति न श्रुतम् दृष्ट्वा देवी न चानीता इति तत्र निवेदितुम्। न युक्तमिव पश्यामि भवद्भिः ख्यातपौरुषैः न हि वः प्लवने कश्चिन्नापि कश्चित्पराक्रमे तुल्यः सामरदैत्येषु लोकेषु हरिसत्तमाः। जित्वा लङ्काम् स रक्षौघाम् हत्वा तम् रावणम् रणे सीतामादाय गच्छामः सिद्धार्था हृष्टमानसाः। तेष्वेवम् हतवीरेषु राक्षसेषु हनूमता किमन्यदत्र कर्तव्यम् गृहीत्वा याम जानकीम्। रामलक्ष्मणयोर्मध्येऽन्यस्याम जनकात्मजा। किम् व्यलीकैस्तु तान् सर्वान् वानरान् वानरर्षभान् वयमेव हि गत्वा तान् हत्वा राक्षसपुङ्गवान्। राघवम् द्रष्टुमर्हामः सुग्रीवम् सह लक्ष्मणम् तमेवम् कृतसङ्कल्पम् जाम्बवान् हरिसत्तमः। उवाच परमप्रीतो वाक्यमर्थवदर्थवित् नैषा बुद्धिर्महाबुद्धे यद्ब्रवीषि महाकपे। विचेतुम् वयमाज्ञप्ता दक्षिणाम् दिशमुत्तमाम् नानेतुम् कपिराजेन नैव रामेण धीमता। कथञ्चिन्निर्जिताम् सीतामस्माभिर्नाभिरोचयेत् राघवो नृपशार्दूलः कुलम् व्यपदिशन् स्वकम्। प्रतिज्ञाय स्वयम् राजा सीता विजयमग्रतः। सर्वेषाम् कपिमुख्यानाम् कथम् मिथ्या करिष्यति विफलम् कर्म च कृतम् भवेत् तुष्टिर्न तस्य च। वृथा च दर्शितम् वीर्यम् भवेद्वानरपुङ्गवाः। तस्माद्गच्छाम वै सर्वे यत्र रामः स लक्ष्मणः। सुग्रीवश्च महातेजः कार्यस्यास्य निवेदने न तावदेषामतिरक्षमाणो यथा भवान् पश्यति राजपुत्र। यथा तु रामस्य मतिर्निविष्टा तथा भवान् पश्यतु कार्यसिद्धिम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षष्टितमः सर्गः।